श्रीशिवाभ्यां नमः। दुर्गाचन्द्रकलास्तुतिः। वेधो हरीश्वरस्तुत्यां विहर्त्रीं विन्ध्यभूधरे हरप्राणेश्वरीं वन्दे हन्त्रीं विबुधविद्विषाम्। अभ्यर्थनेन सरसीरुहसम्भवस्य त्यक्त्वोदिता भगवदक्षिपिधानलीला विश्वेश्वरि विपदपागमने पुरस्तात् माता ममास्तु मधुकैटभयोर्निहन्त्री। प्राङ्निर्जरेषु निहितैर्निजशक्तिलेशैः एकीभवद्भिरुदिताखिललोकगुप्त्यै सम्पन्नशस्त्रनिकरा च तदायुधस्तैः माता ममास्तु महिषान्तकरी पुरस्तात्। प्रालेयशैलतनया तनुकान्तिसम्पत् कोशोदिता कुचलयच्छविचारुदेहा नारायणी नमदभीप्सितकल्पवल्ली सुप्रीतिमावहतु शुम्भनिशुम्भहन्त्री। विश्वेश्वरीति महिषान्तकरीति यस्याः नारायणीत्यपि च नामभिरङ्कितानि सूक्तानि पङ्कजभुवा च सुरर्षिभिश्च दृष्टानि पावकमुखैश्च शिवां भजेताम्। उत्पत्तिदैत्यहननस्तवनात्मकानि संरक्षकाण्यखिलभूतहिताय यस्याः सूक्तान्यशेषनिगमान्तविदः पठन्ति तां विश्वमातरमजस्रमभीष्टवीमि। ये वैः प्रचित्तपुनरुत्थितशुम्भमुख्यैः दुर्भिक्षघोरसमयेन चकारितासु आविष्कृता श्रीजगदार्तिषु रूपभेदा तैरम्बिकासमभिरक्षतु मां विपद्भ्यः। सूक्तं यदीयमरविन्दभवादिदृष्टम् आवर्त्य देव्यनुपदं सुरथः समाधिः द्वावप्यवापतुरभीष्टमनन्यलभ्यं तामादिदेवतरुणि प्रणमामि देवीम्। माहिष्मतीतनुभवं चरुरुं च हन्तुम् आविष्कृतैर्निजरसादवतारभेदैः अष्टादशाहतनवाहतकोटिसङ्ख्यैः अम्बा सदा समभिरक्षतु मां विपद्भ्यः। एतश्चरित्रमखिलं लिखितं हि यस्याः सम्पूजितं सदन एव निवेशितं वा दुर्गं च तारयति दुस्तरमप्यशेषं श्रेयः प्रयच्छति च सर्वमुमां भजेताम्। यत्पूजनस्तुतिनमस्कृतिभिर्भवन्ति प्रीताः पितामहरमेशहराश्रयोऽपि तेषामपि स्वकगुणैर्ददतीं वपुंषि तामीश्वरस्य तरुणि शरणं प्रपद्ये। कान्तारमध्यदृढलग्नतया वसन्ना मग्नाश्च वारिधिजले च रिपुभिश्च रुद्धाः यस्याः प्रपद्य चरणौ विपदस्तरन्ति सा मे सदास्तु हृदि सर्वजगत्सवित्री। बन्धे वधे महति मृत्युभये प्रसक्ते वित्तक्षये च विविधे च महोपतापे यत्पादपूजनमिह प्रतिकारमाहुः सा मे समस्तजननि। शरणं भवानी। बाणासुरः प्रहितपन्नगबन्धमोक्षः तद्बाहुदर्पदळनादुषया च योगः प्राद्युम्निना द्रुतमलभ्यत यत्प्रसादात् सा मे शिवा सकलमप्यशुभं क्षिणोतु। पापः पुलस्त्यतनयः पुनरुत्थितो माम् अद्यापि हर्तुमयमागत इत्युदीतं यत्सेवनेन भयमिन्दिरयावधूतं तामादिदेवतरुणि शरणं गतोऽस्मि। यद्ध्यानजं सुखमवाप्यमनन्तपुण्यैः साक्षात्तमच्युतपरिग्रहमाश्ववापुः गोपाङ्गना किल यदर्चनपुण्यमात्रात् सा मे सदा भगवती भवतु प्रसन्ना। रात्रिं प्रपद्य इति मन्त्रविदः प्रपन्नान् उद्बोध्य मृत्यवधिमन्यफलैः प्रलोभ्य बुद्ध्वा च तद्विमुखतां प्रतनं नयन्ति आकाशमादिजननि जगतां भजेताम्। देशकालेषु दुष्टेषु दुर्गा चन्द्रकलास्तुतिः सन्ध्ययोरनुसन्धेया सर्वापद्विनिवृत्तये। देशकालेषु दुष्टेषु दुर्गा चन्द्रकलास्तुतिः सन्ध्ययोरनुसन्धेया सर्वापद्विनिवृत्तये। देशकालेषु दुष्टेषु दुर्गा चन्द्रकलास्तुतिः सन्ध्ययोरनुसन्धेया सर्वापद्विनिवृत्तये।